हम जय श्री कृष्ण सभी को। हम गणपति अथर्वशीष का पाठ देते हैं हर गण संकष्टी चतुर्थी को। तो 21 बार हम ये पाठ लेते हैं। तो जिस किसी को ये पाठ लेना है वो अपना हैंड रेस कीजिए। मैं उनको अनम्यूट करता जाऊंगा वन बाय वन। सीता दीदी अग्रवाल, जय श्री कृष्ण दीदी। जय श्री कृष्ण भैया। ये आपका वीडियो चालू कर सकते हैं? जी भैया। भैया बोले क्या? हाँ ठीक है दीदी, शुरू कीजिए। ओम श्री ग- श्री गणेशाय नमः। बोलिए गणेश जी महाराज की जय। ओम भद्रं कर्णेभिः शृणुयाम देवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्ट्वांसस्तनूभिः व्यशेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति न पूषा विश्ववेदाः। स्वस्ति नस्ताक्षर्यो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मनस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः त्वं देहत्रयातीतः। त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम्। गणादिपूर्वमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निश्चित गायत्री छंदः गणपतिर्देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणमूषकध्वजं रक्तं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्ता रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याद्य प्रकृते पुरुषात् परम्। अं, भ-
एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण दीदी। जय श्री कृष्ण भैया। तो अक्षदा दीदी। जय श्री कृष्ण दादा। जय श्री कृष्ण दीदी। सुरू करू? हो दीदी, व्हिडिओ चालू करता? हा, चालू करू व्हिडिओ? अच्छा, हा हा. कर. हा. हा ठीक आहे. गणपती अथर्व शीर्ष पाठ. श्री गणेशाय नमः. ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्र पश्येमाक्ष धीर्यजत्राः स्थिरैरगैस्तुष्टुवांसस्तु नुभिः व्यशेम देवहिते यदायुः. ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर् दधातु. ओम शांति शांति शांति. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखिल इदं ब्रह्मासि त्वं साक्षात् त्वमि नित्यं ऋतं वच्मि वदिष्यामि सत्यवच्मि वदिष्यामि. अवत्वं माम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवननुचानमव शिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधारातात् सर्वतो मा पाहि पाहि समन्तात् त्वं चिन्मयः त्वमानं दमयस्त्वं ब्रह्माय त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदीद त्वत्तो जायते सर्वजगदीत तत्त्वतिष्ठति सर्वजगदीत त्वयि लयमेष्यति सर्वजगदीत त्वयि पत्येति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्वः स्वरोम. गुणादिपूर्वमुच्चार्य गुणादिपूर्वमुच्चार्य वर्णादितद तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धं एतत्त्वमनुस्वररूपं गकारः पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्चात्यरूपं बिन्दुरु बिन्दुरुत्तररूपं नादः सन्धानम् संहिता संधि सैष्या गणेश विद्या गुणकरुषि निचृदा गायत्री छंदः गणपतिर्देवता. ओम गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्तैर्भीषामणं मूषकध्वजं रक्तं लम्बोदरं शूर्पणकर्णकं रक्तवासासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः
सुपूजितं भक्तानुकम्पिन देवं जगत्कारणमुच्यतम् अविर्भूतं भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपते नमः प्रथमपतये नमस्तस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमो नमः। श्री गणेशाय नमः। जय श्री कृष्ण दीदी। जय श्री कृष्ण। हेमलता दीदी। जय श्री कृष्ण भाई। दीदी वीडियो चालू कर सकते हैं? हाँ। हाँ ठीक। ओ गणेशाय नमः। ओम नमस्ते गणपते। तुमेव प्रत्यक्ष तत्त्वासि। तुमेव केवलं कर्तासि। तुमेव केवलं धर्तासि। तुमेव केवलं हर्तासि। तुमेव सर्वं खलदिवं ब्रह्मासि। त्वं साक्षादंसि नित्यम्। ऋतुं बीजं सत्यं बीजं अप्त्वङ्मा अभक्तारम् अप्सोतारम् अवदातारम् अवधातारम् अवानुष्ठनं शिष्यम् अव पश्चातात् अव पुरुषातात् अव उत्तरातात् अव दक्षिणातात् अव चौधरातात् अवधारतात् सर्वतं मा पाहि पाहि समादात् तं वाङ्मयश्च चिन्मयः त्वम् आनन्दमयश्च ब्रह्ममयः त्वं सच्चिदानन्ददित्वसि त्वं प्रत्यक्षः ब्रह्मासि त्वं ज्ञानमय विज्ञानमयसि सर्वं जगदिदं तत्त्वः जायते सर्वं जगदिदं त्वं तत्त्वं तिष्ठति सर्वं जगदिदं त्वयि नश्यति सर्वं जगदिदं त्वया प्रत्येति त्वं भूमि रोप नलो नील नवः चं चात्व तं चात्वाराणि भक्पदानि तं गुणत्रयातीतः तं अवस्थातायतीतः तं देहत्रायतीतः तं कालत्रायतीतः तं मूलाधार स्थितस्य नित्यं तं शक्तितात्मकः तं योगिनं ध्यायति नित्यम् तं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूभवस्वरूपम् गणादिपूर्वजं वन्नादि तदनान्तरम् अनुस्मारः परातरः अर्थे दुलंसितं तारणिं रुद्धम् एतं मनुष्यरूपं गाकारपूर्वरूपम् आकारमध्यमरूपम् अनुस्मारश्च तरूपम् बिन्दु बिन्दुत्रातरूपं नानादिसन्धानं सहितं सिद्धि शेषाय गणेश विद्याय गणकऋषिः निच्छन्द गायत्री छन्दः गणपति देवता ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं पाशं पाशं
कोशधारिणं दूतं च भरतं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तपाशशं रक्तगन्धानुलिप्ताङ्गं रक्ते पुष्पे सुपूजितं भक्तानुकम्पिनं देव जगत्कारणम् उच्यतम्। आविर्भूतश्च श्रेष्ठाद्य प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यस्य योगी योगिनां वरः। नमः प्रतप्रते नमः गणपते नमः प्रथमाप्रते नमस्ते लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओम गणेशाय नमः। जय श्री कृष्ण दीदी। जय श्री कृष्ण। प्रीता प्रीता दीदी, श्री कृष्ण दीदी, हा. व्हिडिओ चालू करू शकता? घ्या दीदी. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वखल्विन्दं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् पश्चातात् पुरस्तात् उत्तरातात् दक्षिणातात् चोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वयि चिन्मय त्वमानन्दमयस्त्वं ब्रह्मय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं तत्त्वो जायते सर्वै जगदिदं त्वत्तस्तिष्ठति सर्वै जगदिदं त्वयि लयमेषति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरमनुस्वार परतः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपम् पिन्तुरुत्तररूपं नादसन्धानं सविता सन्धिः चैषा गणेश विद्या गणक ऋषिः निचृगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणमूषकध्वजम् रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। जय श्री कृष्ण दीदी। ज्योति दीदी जय श्री अग्रवाल। श्री गणेशाय नमः। ओम नमस्ते श्री गणेशाय नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि
तमेव केवलं हर्तासि। एक मिनिट। तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वे जगदिदं त्वत्तो जायते सर्वे जगदिदं त्वत्तिष्ठति सर्वे जगदिदं त्वयि लयमेष्यसि सर्वे जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम्। गणादीं पूर्वमुच्चार्य वर्णादीन् तदन्तरम् अनुस्वार परतरः अतेन्द्रुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्यत्वरूपं बिन्दुरुत्तररूपं नादसंज्ञानं संहिता संधिः शेषा गणेश विद्या गणक ऋषिः निश्रुत गायत्री छंदः गणपतिर्देवता। ओम गण गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्ते चतुरहस्तं पाशमङ्कुशधारिणं रक्ते च वरदं हस्ते बिभ्राणं मूषकध्वजनं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकं तीर्णं देवै जगत्कारणमुच्यतम् आविर्भूते च सृष्टयादो प्रकृते पुरुषत्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री गणेशाय नमः। जय श्री कृष्ण दीदी। जय श्री कृष्ण। अंजना दीदी। जय श्री कृष्ण दादा। जय श्री कृष्ण। हाँ सुरू करू? हाँ घ्या दीदी। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वै जगदिदं त्वत्तो जायते
सर्वैः जगदिदं त्वत्तष्टिष्ठति सर्वैः जगदिदं त्वयि लयमेष्यति सर्वैः जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्ध्यानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निच्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदय च वर्धं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतै च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदरा एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण दीदी। जय श्री कृष्ण। वीणा दीदी, दीदी व्हिडिओ जी चालू करू शकता? ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अब त्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात् नन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वैः जगदिदं त्वत्तो जायते सर्वैः जगदिदं त्वत्तस्तिष्ठति सर्वैः जगदिदं त्वयि लयमेष्यति सर्वैः जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मक त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रिद्धम् एतत् तव मनुस्वरूपम् गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता संधि सैषा गणेश विद्या
गणकृषी निश्चित गायत्री छंद गणपतिर्देवता ओम गंग गणपते नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदय च वर्धं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतैः च सृष्टियादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः श्री गणेशाय नमः जय श्री कृष्ण। जय श्री कृष्ण दीदी। भारती दीदी। जय श्री कृष्ण भैया। क्या दीदी? श्री गणेशाय नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलुदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् वृत्तं वच्मि सत्यं वच्मि। दीदी थोडा मोबाईल जवळ घेतात का? आवाज खूप कमी येतोय. हो हो। अवत्वं माम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमविष्यतम् अवपश्चातात् अपुरस्तात् अवधरातात् अवदक्षिणातात् अवचोदातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयोऽस्मै चिन्मयः त्वम् आनन्दमय स्वब्रह्ममयः त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ध्यानमय विज्ञानमयोऽसि सर्वे जगदिदं त्वया जायते सर्वे जगदिदं त्वया तिष्ठति सर्वे जगदिदं त्वयैलयमेष्यति सर्वे जगदिदं त्वया प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारौ स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मर्भूस्वरूपम् गणादि पूर्वमूर्छाय वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेऽनुलसितं तारेण रुद्रम् एतत्तमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुस्तरूपं नादसन्धानं सहिता सन्धिः शेषा गणेश विद्या गणक ऋषिः निच्छिद्र गायत्री छन्दः गणपति देवता ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पाशमकुशधारिणं रदच्च वरदहस्तबिम्बाक्षं मुषकध्वजं रक्तलम्बोदर सूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तानं रक्तपुष्पेषु पूजितं भक्तानुकम्पने देव जगत्कारणमुच्यतम् आविर्भूते च सृष्टयादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमो प्रथमपते नमो स्थूलंबोदराय एकदंताय विघ्ननाशिने
शिवसुताय श्री वरदमूर्ते नमो नमः. जय श्री कृष्ण भैया. जय श्री कृष्ण दीदी. उज्ज्वला दीदी, जय श्री कृष्ण. जय श्री कृष्ण दादा. दीदी फास्ट घेता येते तुम्हाला 2-3 मिनिटात? हो हो घेता येते. ओम नमस्ते हा ठीक. गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं तं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवामिदानम् अवशिष्टम् अवपश्चातात् अपुरस्तात् अवुत्तरातात् अवदक्षिणात्तात् अवचोर्भातात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दस्मयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तः तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायि योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादीं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरचितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् ककारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं सय्या संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता. ओम गम गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्तबिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवैः जगत्कारणमुच्चपच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. ओम गम गणपतये नमः. सिद्धिविनायक नमः. जय श्री कृष्ण दीदी, खूप छान. झालं दादा. हा हा पूर्ण झालं, ठीक आहे. जय श्री कृष्ण. जय श्री हा. कृष्ण. मी मीटिंग एकदा परत रिस्टार्ट करतोय. ज्यांचं राहिलंय त्यांनी परत एकदा आपले हँड रेज करायचे आणि ज्यांचं झाले त्यांना हँड डाऊन करून घ्यायचे. तर मीटिंग रिस्टार्ट करत आहे. सर्वांनी परत एकदा त्याच लिंकवर जॉईन व्हायचं सर्वांनी. जय श्री कृष्ण सर्वांना.